अथ अन्त्यप्रसादि स्थलम् लयः सर्वपदार्थानाम् लयः सर्वपदार्थानाम् अन्त्य इत्युच्यते बुधैः अन्त्य इत्युच्यते बुधैः प्रसादोऽनुभवस्तस्य प्रसादोऽनुभवस्तस्य तद्वानन्त्यप्रसादवान् तद्वानन्त्यप्रसादवान् देवतीर्यङ् मनुष्यादि देवतिर्यङ् मनुष्यादि व्यवहार विकल्पना व्यवहारविकल्पना माया कृता परे तत्वे माया कृता परे तत्वे तल्लये तत्क्षयो भवेत् तल्लये तत्क्षयो भवेत् साक्षात्कृते परे तत्त्वे साक्षात्कृते परे तत्त्वे सच्चिदानन्दलक्षणे सच्च सत... चिदानन्दलक्षणे क्वपदार्थ परिज्ञानम् क्वपदार्थ परिज्ञानम् कुतो ज्ञातृत्वसम्भवः कुतो ज्ञातृत्वसम्भवः पदार्था स्वप्न पदार्था स्वप्न यथा बोधे लयम् गताः यथा बोधे लयम् गताः तथा संसारजा भावा तथा संसारजा भावीयन्ते ब्रह्म बोधतः लीयन्ते ब्रह्म बोधतः सुषुप् तस्य यथा वस्तु शुषु तस्य यथा वस्तु न किञ्चिदपि भासते न किञ्चिदपि भासते तथा मुक्तस्य जीवस्य तथा मुक्तस्य जीवस्य न किञ्चिद्वस्तु दृश्यते न किञ्चिद्वस्तु दृश्यते <laughs> यथाकाशमवित् यथाकाशमविच्छिन्नम् निर्विकारम् यथा स्वरूपतः निर्विकारं स्वरूपतः तथा मुक् तस्य जीवस्य तथा मुक्तस्य जीवस्य स्वरूपमवशिष्यते स्वरूपमवशिष्यते न किञ्चिदपि मुक्तस्य न किञ्चिदपि मुक्तस्य दृश्यं कर्तव्यमेव वा दृश्यं कर्तव्यमेव वा सुखस्फूर्तिस्वरूपेण सुखस्फूर्तिस्वरूपेण निश्चला स्थितिरुच्यते निश्चला स्थितिरुच्यते शिवाद्वैतपरिज्ञाना शिवाद्वैतपरिज्ञाना शिथिलाशेषवस्तुनः शिथिलाशेषवस्तुनः केवलं संविदुल्लास केवलं संविदुल्लास दर्शिनः केन को भवेत् दर्शिनः केन को भवेत् इति अन्त्यप्रसादि स्थलम्